ॐ तं सूर्यादिति नन्दनौ मुनिर्वरैः विद्याधरैर्पूजितं गन्धर्वैरपि किन्नरैः सुरगणैः शारद्यं सदावस्थितं। गोत्रं काश्यपसपतैव तरगौ देशे कलिङ्गतरौ रुद्राग्निप्रभवौ गृहाणं भगवन् क्षमायं पूजाममं क्षमायं पूजाममं। ॐ नमो भगवते तुभ्यं नमस्ते जातवेदसे दत्यमर्ह्यमया भानुं त्वां गृहाणं नमस्तुते। सर्वदेवाधिदेवायं आदिव्याधिविनाशिनो इमं गृहाणं मे देवं सर्वव्याधिर्विनश्यते सर्वव्याधिर्विनश्यते। ॐ ह्रीं हं समर्तण्डभैरवाय प्रगाय शक्तिसंहिताय इदमर्घ्यं स्वाहा। नमः सूर्यनारायणाय नमः।